ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ಲೋಕಾಧ್ಯಯನಂ ಇತ್ಯಾಖ್ಯಾಯಾಂ ಮಾಲಿಕಾಯಾಂ ಅದ್ಯತನ ಶ್ಲೋಕಃ ಅತ್ರ ಯುಷ್ಮಾಕಂ ಪುರತಃ. ಗಾವೋ ಮೇ ಮಾತರಃ ಸಂತು ಪಿತರಃ ಸಂತು ಗೋವೃಷಾಃ ಗ್ರಾಸಮುಷ್ಟಿರ್ಮಯಾ ದತ್ತಾ प्रतिगृह्णन्तु मातरः. अस्य श्लोकस्य पदच्छेदः एवं भवेत्. गावः मे मातरः सन्तु पितरः सन्तु गोवृषाः ग्रासमुष्टिः मया दत्ता प्रतिगृह्णन्तु मातरः. अर्थानुगुणम् अन्वयः एवं भवेत्. गावः मे मातरः सन्तु गोवृषाः पितरः सन्तु ग्रासमुष्टिः मया दत्ता हे मातरः प्रतिगृह्णन्तु. अत्र अयं संस्कृतार्थः विद्यते. अस्माकं सर्वेषां कृते बाल्यावस्थायाम् एव दुग्धरूपम् आहारं यच्छति गोमाता. यदा वयं जन्म प्राप्तवन्तः तदा मातुः स्तन्यं पीत्वा वयं जीवनस्य आरम्भं कुर्मः. एवमेव आजीवनं जीवनपर्यन्तं वयं गोः क्षीरं पीत्वा जीवनं कुर्मः. अतः स्वीयदेहस्य रक्तमेव आहाररूपेण परिवर्त्य यच्छति माता. तथैव मातुः सदृशी एव भवति गौः. अतः तादृश्यः गावः मे मातरः सन्तु भवन्तु, मम जनन्यः भवन्तु गोमातरः. पुनश्च यः पिता क्षेत्रे आतपे कार्यं करोति सः भवति अस्माकं पिता. तादृश पितृसदृशाः भवन्ति गोवृषाः. यतः ते धान्यक्षेत्रेषु आतपेषु कार्यं कृत्वा आहारं यच्छन्ति अस्माकं कृते. अतः गोवृषाः अस्माकं पितरः भवन्तु. तदर्थं कृतज्ञतारूपेण अहं मुष्टिपरिमितं ग्रासं यच्छामि. एषा ग्रासमुष्टिः मया दत्ता, अहम् इदानीं यच्छन्नस्मि. हे मातरः प्रतिगृह्णन्तु, कृपया स्वीकुर्वन्तु. अथवा मातरः गोमातरः मया ग्रासमुष्टिः या दत्ता अस्ति तां ग्रासमुष्टिं गोमातरः स्वीकुर्वन्तु इति अत्र प्रार्थना अस्ति. गावो विश्वस्य मातरः इति प्रसिद्धा उक्तिः अस्ति. एवं गोमातुः प्रार्थना अस्मिन् श्लोके वर्तते. अयं श्लोकः अनुष्टुप् छन्दसि विद्यते. एकवारं गायाम. गावो मे मातरः सन्तु पितरः सन्तु गोवृषाः ग्रासमुष्टिर्मया दत्ता प्रतिगृह्णन्तु मातरः. एतस्य श्लोकस्य कण्ठपाठं कुर्वन्तु. अग्रिमं श्लोकं स्वीकृत्य आगमिष्यामि. तावत्पर्यन्तं शुभमस्तु. धन्यवादः.